శ్రీమద్ వాల్మీకి రామాయణం కిష్కిందా కాండం అష్ట చరింశ సర్గ అంగదాదిబీర్ యుతో హనుమాన్ వింధ్య గహన గహ్వరాదిషు సీతం వ్యచినోత్

कांत कांतार भ्रमण परिश्रान्तास्ते क्वचन वृक्षमूलम उपाजग्मुहु सहतार अंगदाभ्याम चतु सहसाहनुमान कपिहि सुग्रीवेनयतो दिशष्टं गन्तुम देशं प्रचक्रमे सतु दूरप अदूरम उपागम्य सर्वैस्तेहि कपि कपिसत्तमैहि ततो विचित्य विन्द्यस्य गुहाश्व गहनानि च पर्वताग्र नदी दुर्गान् सरांसि विपुल द्रुमान् वृक्ष खंडाश विविधान् पर्वतान् सर्वे वानर सर्वतो दिशं न सीतां द्रश् दृश्य ददृशेर् वीरै मैतिलिं जनकआत्मजां ते बक्षयन्तो मूलानि फलानि विविदान्यपि अन्वेशमान दुर्दर्श न्यवसंस्तत्र तत्रह सतुदेशो हरन्वेशो गुहागहनवान गुहागहनवान महान निर्जलं निर्जनं शून्यं गहनं गोरदर्शनं

यत्र बन्ध्य पला वृक्षानि विपुष्पाः पर्णवर्जिताः निस्तो या सरितो यत्र मूलं यत्र सुदुर्लभं न सन्ति महिषा यत्र न मृगा न च हस्तिनः शार्दूला प्रक्षिणो वापि ये चान्येव न गोचराः न चात्र वृक्षात् नौषध्यो न कल् कल् वल्क वल्लयो नवल्योनापि नापि विरु विरुदः स्निग्धपत्रास्थले श्रिक, यत्र पश्मिन्य पद्मिन्यः पु, पुल्लपङ्कजाः प्रक्षणीया सुगन्धाश्च भ्रमरैश्च विवर्जिताः कण्डुर्नाम महाभागः सत्यवादी तपोधनः महर्षि परमामर्षिं नि, नियमै दुष्प्रदर्शनः प्रदर्शनः तस्य तस्मिन् वने पुत्रो बालको तदवार्षिकः तदा तस्य वार्षिकः तस्य तस्मिन् पुत्रो बालको दशवार्षिकः दशवार्षिकः तस्य तस्मिन् वने पुत्रो बालको दशवार्षिकः जीवितान्ताय क्रुद्धस्तेन महामुनिः तेन धर्मात्मना शब्दम् कृत्स्नं तत्र महध्वनं अशरण्यं दुरादर्श दुरादर्शम् मृगपक्षिविवर्जितं तस्य ते काननान्तांस्तु गिरीणां कन्दराणि च प्रभवानि नदीनांच विचिन्वन्ति समाहिताः तत्र चापि महात्मनो नापश्यं जनकात्मजाम हद्दारं रावणं वापि सुग्रीवप्रियकारिनः ते प्रविश्यतु तं भीमं लतागुल्मसमावृतम् ददृशु भीमसुरं सुरनिर्भयं तं दृष्ट्वा घोरं स्थितं शैलमिवासुरं गाढं परिहिता सर्वे दृष्ट्वा तं परिव पर्वतोपमं सोऽपि न तान् वानरान् सर्वान् नष्टा बलि अभ्य अभ्यदावत संक्रुद्धो मुष्टिमुद्यम्य सङ्गतं सं, तमापतन्तं सहसा वालिपुत्रोऽ वालिपुत्रोऽङ्गदस्तदा रावणोऽयमिति ज्ञात्वा तलेनाभिजगानः सवालिपुत्राभिहतो वक्त्राोणीतमुद्भवन्मुद्भवन् मुद्वनम् उद्भवन् असुरो न्यपत भूमौ पर्यस्य इव पर्वतः ते तस्मिन् निरुच्छासे वानराजित काशिनः विचिन्वन् विछिन, प्रायशस्तत्र सर्वं तेगिरि गिरि गंगर गिरि गह्वरं विचितं तु ततः सर्वं सर्वे ते देवा अन्यदेवापरं गोरं विविशुर गिरि गह्वरं ते विचित्य पुनः खिन्न विनिष्पत्य समागताः एकान्ते वृक्षमूले तु निशे दुर्दश् दुर्दीनमानसाः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे अष्टचत्वारिंशः सर्गः